ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अद्य वयम् अग्रे तत्पुरुषसमासे पठामः। तत्र गतपाठे अस्माभिः द्विगुप्राप्तापन्नालं पूर्वगतिसमासेषु प्रतिषेधो वक्तव्यः इति यद्वार्तिकं तस्य उदाहरणानि दृष्टानि। तेषु च उदाहरणेषु पर्वलिङ्गतायाः बाधः एतेन वार्तिकेन कृतः। तत्र क्रमशः पञ्चकपालः पुरोडाशः, प्राप्तजीविकः, आपन्नजीविकः, अलङ्कुमारिः, निष्कौशाम्बिः इत्यादीनि उदाहरणानि दृष्टानि। ततः परं पूर्ववदश्ववडवौ इति सूत्रे विचारः कृतः। पूर्ववत् इति पदग्रहण चारितार्थ्यं तस्य किं प्रयोजनं तच्च विचारितम्। ततः परं रात्राह्नाः पुंसि इति सूत्रम् आरब्धं वर्तते। तस्य सूत्रार्थः दृष्टः। तत्र च कथमिदं सूत्रं सनपुंसकम् इत्यस्यापि परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यस्यापि अपवादः भवति इति अस्माभिः विषयः आरब्धः। तस्य च समाधानं ग्रन्थकारेण इत्थमुक्तम्। अनन्तरत्वात् परवल्लिङ्गतापवादोऽयं परत्वात् समाहारनपुंसकतां बाधते इति। तत्र काचित् परिभाषा अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति परिभाषया प्रकृते परवल्लिङ्गतायाः अयम् अपवादः भवति। कः? रात्राह्नाः पुंसि इति। अपि च परत्वात् नाम सनपुंसकम् इत्यस्मै इदं परत्वं भजते इति कृत्वा तस्यापि अपवादः भवति। रात्राह्नाः पुंसि इति सूत्रम्। अतः सूत्रद्वयस्यापि समाहारनपुंसकत्वात् अहोरात्र इत्यत्र प्राप्तं यन्नपुंसकत्वं तस्यापि अपि च पर्वल्लिङ्गतायाः अपि उभयोः अपि अपवादत्वेन इदं तिष्ठति। अतः अहोरात्रः इत्यत्र रात्रान्तत्वात् रात्राह्नाः पुंसि इत्यनेन सूत्रेण तत्र पुंलिङ्गत्वमेव भवति। तत्र च व्याख्यात्रा कस्मिंश्चित् पूर्वपक्षे उपस्थापिते पुरस्ताद अपवादन्यायम् आदाय पुंस्त्वविधेः परलिङ्गतामात्रापवादत्वात् इति यदुक्तम् तत्तु न युज्यते। कुतः? पुरस्तात् अपवादन्यायस्य अत्र अप्रवृत्तेः। अतः इदानीं कदाचित् तदेव पुरस्तादपवादन्यायस्य चारितार्थ्यं प्रकृते भवितुम् अर्हति वा इत्यत्र तु भवन्तः श्रोतृभ्यः चिन्तनं करिष्यन्ति इति मया गतपाठे अपि उक्तम् आसीदेव। अन्यथा तद् चिन्तनानन्तरम् अयुक्तमिति भाति यदि, तर्हि एषा पङ्क्तिः नितान्तं परिष्कृत्य इतः वारणीया एव। तत्र अस्मिन् विषये पाठभेदः अपि अस्माभिः यदा दृष्टः तत्रापि एषः एव न्यायः उट्टङ्कितः दृश्यते। पुरस्तादपवादन्यायः स तु न्यायः न युज्यते, परन्तु अस्मिन् सन्दर्भे तत्र व्याख्यातृभिः अथवा सम्पादकैः पादटिप्पणीद्वारा वा किञ्चित् स्पष्टता कर्तव्या येन अध्येतॄणां तत्र संगतिः स्यात् इति।
भवतु अधेतॄणां सौकर्यं यथा स्यात् इति भवतु। अपि च एका जिज्ञासा मनसि भवतां भवितुम् अर्हति। सा का नाम सनपुंसकम् इत्यस्य परत्वात् बाधः क्रियते केन रात्राह्नाः पुंसित्यनेन। तदवदेव पर्वल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति पर्वल्लिङ्गतायाः अपि बाधः भवितुम् अर्हति वा? बाधः भवितुम् अर्हति खलु? परत्वात् बाधः भवितुम् अर्हति खलु? कस्य? पर्वल्लिङ्गतायाः पर्वलिङ्गविधायकसूत्रस्य केन रात्राह्नाः पुंसित्यनेन। तर्हि तत्र कुतः अनन्तरत्वात् इत्युच्यते इति चेत् तत्र परिभाषायाः कस्याश्चित् विशेषः अस्ति। मया सा परिभाषा उक्ता एव। अनन्तरस्य विदर्भः भवति प्रतिषेधो वा इति। तया परिभाषया अत्र नियमनं क्रियते। सा च परिभाषा यत्र आयास्यति तत्र तस्याः स्पष्टता भविष्यति। अतः सद्यः तस्याः विस्तरेण अत्र चर्चा न क्रियते। नाम सा परिभाषा अत्र मूलेन चर्चिता इति कृत्वा सद्यः तत्र विचारः न क्रियमाणः वर्तते। यत्र आयास्यति तत्र वयं तस्याः परिभाषायाः नूनमेव समन्वयनं करिष्यामः। भवतु सद्यः सा परिभाषा अस्मिन् द्वितीये भागे नाम समास तद्धितादिषु चर्चिता इति पूर्वं चर्चिता अस्ति। क्व प्रथमे भागे चर्चिता अस्ति। तत्र तस्य क्व चर्चिता अस्ति चेत् तत् किञ्चित् भवतां कृते इङ्गितं करोमि। तत्र गत्वा वयं द्रष्टुं शक्नुमः। सूत्रसङ्ख्या अस्ति 359 अत्पूर्वस्य इति। हन्तेरत्पूर्वस्य न सिणत्वं नान्यस्य प्रघ्नन्ति इति। योगविभागसामर्थ्यात् अनन्तरस्य विधिर्वा प्रतिषेधो अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायं बाधित्वा एकाजुत्तरपदेन इति णत्वमपि निवर्तते। अत्पूर्वस्य इति सूत्रपठनसमये हलन्तपुल्लिङ्गाधिकारे परिभाषा एषा पठ्यते। तत्र गत्वा द्रष्टव्या। तदा अत्र सङ्गतिः जायते। तद्वत् अत्रापि अवगम्यते। नाम कुतः तस्य न्यायस्य प्रकृते अपेक्षा वर्तते इति। भवतु नाम एवं तर्हि प्रकृते शास्त्रद्वयस्यापि निवृत्तिः प्राप्तौ सत्याम् एतेन वारणं क्रियते रात्राह्नाः पुंसि। अपि च कदाचित् एवमपि भवितुमर्हति। व्याख्यात्रा पुरस्तादपवादन्यायः यः उक्तः तत्स्थाने तस्य काचित् भिन्ना विवक्षा आसीत्, परन्तु प्रमादवशाद्वा अथवा अनवधानाद्वा तथा सः तत्र पूर्वपक्षे व्याख्यायान् लिखितवान्। अन्यथा सुतराम् अस्य न्यायस्य प्रकृते प्रवृत्तिरेव नास्ति। भवतु नाम इदानीं उदाहरणं कथयति अधुना। अहोरात्र इति। अहश्च रात्रिश्च तयोः समाहारः इति द्वन्द्वे परत्वात् नपुंसकत्वम् अपवादत्वात् परवल्लिङ्गं बाधित्वा अनेन पुंस्त्वम्। परत्वात् नपुंसक नाम परशास्त्रम् अस्ति इदम्।
रात्राः पुंसि इति खलु। तर्हि सनपुंसकम् इत्यस्य तु परत्वात् बाधः भवति, विप्रतिषेधे परं कार्यम् इति। सनपुंसकम् इत्यस्यापि प्राप्तिः, रात्राः पुंसि इत्यस्यापि प्राप्तिः, अतः परत्वात् अस्य एव तत्र प्रवृत्तिः, कस्य, रात्रान्हाः इत्यस्य। अपवादत्वात् पर्वल्लिङ्गमपि बाधित्वा, पर्वल्लिङ्गं द्वन्द्व तत्पुरुषयोः इत्यस्य अपवादः अयं भवति। येन नाप्राप्ते यो विधिरारभ्यते स तस्य अपवादः, अतः पर्वल्लिङ्गमपि बाधित्वा अनेन पुंस्त्वं भवति। अतः अहोरात्रः इत्येव व्यवह्रियते, न तु तत्र अहोरात्रम् इति। अथवा पर्वल्लिङ्ग इति चेत् तत्र तर्हि द्वन्द्वः इतरेतरयोगस्य विषयः इति अस्माभिः प्रतिपादितमेव, तस्य प्रवृत्तौ सत्यां तु अहोरात्रौ इति स्यात्, परन्तु न अहोरात्रौ इति अपेक्षितं, न च अहोरात्रम् इति अपेक्षितम्, अहोरात्रः इत्येव प्रयोगः अपेक्षितः। तत्र कथयति तदेव, तत्र अहश्च रात्रिश्च इति भवति, अस्माभिः पूर्वम् अहोरात्रः इति प्रयोगः साधितः एव, तस्य पुंस्त्वविधानम् अत्र पठ्यमानं वर्तते। क्व अहः सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः इत्यनेन सूत्रेण तत्र अच् इति प्रत्ययः क्रियते समासान्तः। रात्रि इत्यत्र इकारस्य लोपः भवति, अहोरात्रः इति रूपं सिद्ध्यति। एवं खलु। इति तु रात्रान्तस्य पुंस्त्वस्य उदाहरणम्। इदानीम् अह्नान्तस्य पुंस्त्वस्य उदाहरणं द्रष्टव्यम्। तत्र उदाहरणम् उदाह्रियते पूर्वाह्णः इति। अह्नः पूर्वम् इति एकदेशी समासः, पूर्वापराधरोत्तरम् एकदेशिनैकाधिकरणे इत्यनेन। ततः पूर्व अहन् इत्यवस्थायां राजाः सखिभ्यश्टच् इत्यनेन टच् समासान्तः अह्नो न एतेभ्यः पठितं सूत्रमस्माभिः तेन अह्नादेशः। अतः पूर्व अह्न अह्न इत्यत्र अकारलोपः, पूर्वाह्न मेलनेन पूर्वाह्न इति सिद्ध्यति। सुसस्य ऋत्विसर्गे पूर्वाह्नः। परवल्लिङ्गं नपुंसकं च बाधित्वा पुंस्त्वम्, तदेव परवलिङ्गतां प्रबाध्य, अपि च सनपुंसकम् इत्यनेन प्राप्यमाणं नपुंसकलिङ्गं च प्रबाध्य प्रकृते एतेन तत्र पुंस्त्वं भवति। अतः पूर्वाह्णः इति अकारान्तपुल्लिङ्गत्वेन व्यवह्रियते, न तु तत्र नपुंसकलिङ्गत्वेन व्यवहर्तव्यम् इत्यर्थः। अस्तु, ततः अग्रिमः प्रयोगः वर्तते ज्यहः इति। अहन् इति शब्दान्तस्य इदानीं तत्र पुंस्त्वं भवति। एवं खलु। कथयति द्वयोः अह्नोः समाहारः इति विग्रहः, द्विगुसमासः, तद्धितार्थोत्तरपदसमाहारे च टच्, द्वि अहन् टच्, टिलोपः द्वि अह् अद्यः, न संख्यादेः समाहारे इति अह्नादेशनिषेधः। अयं निषेधः अपि अस्माभिः पठितः खलु। संख्यादेः समाहारे गम्यमाने अह्नादेशः न भवति, अतः अह्नादेशप्रसक्तिः अत्र नास्ति संख्यादित्वात्। प्रकृते पर्वल्लिङ्गं बाधित्वा पुंस्त्वं विधीयते। अतः द्व्यहः इत्येव तत्र
प्रयोगः भवति। सप्ताहः, दशाहः, एकादशाहः इत्यादीनि अपि उदाहरणानि भवितुम् अर्हन्ति इत्यर्थः। इति तृतीयः यः शब्दः अहन् इति पठितः रात्राः हाः पुंसि इत्यत्र तदन्तस्यापि प्रकृते तत्र पर्वल्लिङ्गतायाः निषेधः एतेन सूत्रेण उक्तः। कथयति उत्तरपदस्य अहन् शब्दस्य अकारान्तत्वाभावान्न स्त्रीत्वम् खलु। नाम प्रकृते द्विगुसमासः अस्ति। उत्तरपदं यत् अस्ति यत्र तत् किम् अहन् इति अस्ति। अकारान्तत्वं तु तस्य पश्चात् समासान्तं टचं कृत्वा वयं प्राप्नुमः खलु। अतः पठिष्यमाणवार्तिकेन अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः। तेन अत्र स्त्रीत्वं न शङ्कनीयं। यथा त्रिलोकी इत्यादिषु त्रयाणां लोकानां समाहारः अथवा पञ्चानां पूलानां समाहारः पञ्चपूली इति निर्मास्यते। अतः तेन प्रकृते स्त्रीत्वं न शङ्कनीयम्। कुतः न शङ्कनीयम् इति चेत् अकारान्तोत्तरपदत्वं नास्ति। तद्वार्तिकाय तु अकारान्तोत्तरपदत्वम् अपेक्षितं। प्रकृते तु उत्तरपदम् अहन् इति अस्ति। यस्तु अकारः तत्र श्रूयते स तु समासान्तटचः अकारः, न तु पदस्य अकारः इत्यर्थः। नाम न तु उत्तरपदस्य अकारः, समस्तपदस्य तु सः अकारः भवितुम् अर्हति। तत्र तु क्लेशो नास्ति। परन्तु उत्तरपदं यद् वर्तते तस्य अकारान्तोत्तरपदत्वं प्रकृते नास्ति। तस्य तु नकारान्तोत्तरपदत्वमेव अस्ति अहन् इति। अग्रे कथयति तदेव समासान्तस्य समासभक्तत्वात्। एवं खलु। नाम समासान्तप्रत्ययः यः उक्तः वर्तते सः समासभक्तः वर्तते। न समासात् भिन्नः सः वर्तते। सः समासान्तत्वं भजते, न तु समासांशत्वं भजते इति। अतः अकारान्तत्वं द्व्यः इत्यस्य न चिन्तनीयम्। अकारान्तोत्तरपदत्वं द्व्यः इत्यस्य न चिन्तनीयम्। अन्यथा तत्र स्त्रीत्वापत्तिः स्यात् अकारान्तोत्तरपददिगो स्त्रियामिष्टः इत्यनेन। एवं खलु। एवं तर्हि क्रमशः उदाहरणत्रयं प्रदत्तं। रात्रेः पूर्वभागः पूर्वरात्रः, ततः पूर्वम् अहोरात्रः। पूर्वरात्रः तु सत्यं पूर्वरात्रः एतेन न विचारितः। व्याख्यात्रा तद् उदाहरणं नोक्तम्। अतः तदपि उदाहरणम् अत्र चिन्तनीयम्। किमपि नास्ति। अहोरात्रः इत्यत्र तु समाहारः आसीत्। रात्रेः पूर्वभागः पूर्वरात्रः इत्यत्र एकदेशी समासः वर्तते, यथा पूर्वाह्णः इत्यत्र अस्ति। अन्यत् सर्वं कार्यम् अहोरात्र इतिवत् समासान्तः टच् सर्वैकदेशसङ्ख्यात पुण्यात् तत्र एकदेश इति ग्रहणसामर्थ्यात् अच् प्रत्ययः समासान्तः टच् प्रत्ययः अवगन्तव्यः। तेन च टच् न अच् सर्वैक इत्यनेन अच् इति प्रत्ययः क्रियते। अतः पूर्वरात्रः अपि यथा अहोरात्रः इति साधितः तद्वदेव। विग्रहे वैभिन्यं वर्तते। अहश्च रात्रिश्च अहोरात्रः इति भवति। प्रकृते तु रात्रेः पूर्वम् अथवा पूर्वभागः इति विग्रहद्वारा पूर्वरात्रः इति सिद्ध्यति। तत्रापि पुंस्त्वं रात्राह्नाः पुंसि इत्यनेन भवति। पूर्वाह्णः इति तु अस्माभिः प्रयोगः दृष्ट एव, द्व्यः इत्यपि दृष्ट एव। अग्रे वार्तिकम् अस्ति। वार्तिकं न लिङ्गानुशासनस्य इदं सूत्रं भवति। वार्तिकं नास्ति।
सूत्रं किम् अस्ति? संख्यापूर्वं रात्रं क्लीबम् इति। संख्यापूर्वं यस्य तत् संख्यापूर्वं रात्रं संख्यापूर्वं प्रथमान्तं पदं, रात्रं प्रथमान्तं पदं, क्लीबम् इत्यपि प्रथमान्तं पदम् कथयति। लिङ्गानुशासनसूत्रमिदम् नाम लिङ्गानुशासने इदं सूत्रं पठितम्। न त्वष्टाध्यायीस्थं सूत्रम्, अष्टाध्याय्याः इदं सूत्रं न भवति। नापि वार्तिकम् अपि इदं नास्ति। कुतः? भाष्ये अदर्शनात्, भाष्ये न दृश्यते इत्यतः। परन्तु लिङ्गानुशासने तु अस्ति, अतः तत्रत्यम् इदं सूत्रम् अस्तु। तत्र कथयति रात्राः पुंसि इत्यस्य अयम् अपवादः। एवं खलु? कः प्रयोगः? द्विरात्रम्। एवं खलु? द्वयोः रात्र्योः समाहारः। तद्धितार्थोत्तरपदसमाहारे च इत्यनेन समाहारद्विगुः। अतः समाहारद्विगुः अस्ति इति कृत्वा तत्र सनपुंसकम् इति सूत्रं प्रबाध्य रात्राः पुंसि इत्यनेन सूत्रेण रात्रान्तत्वात् पुंस्त्वं प्राप्यते। परन्तु अनेन लिङ्गानुशासनस्य वार्तिकेन रात्रान्हाः इति इत्यस्यापि बाधः क्रियते। अतः प्रकृते पुंलिङ्गत्वमेव नपुंसकत्वमेव भवति। तत्र किमित्युच्यते? द्विरात्रि इत्यस्मात् तत्र समस्तपदात् अहस्रवैकदेशसङ्ख्यात पुण्याच्च रात्रेः इत्यनेन सूत्रेण तत्र अच् प्रत्ययः भवति। कुतः? तत्र संख्या तत्पुरुषस्य संख्या व्ययादेः, तत्पुरुषस्याङ्गुलेः संख्या व्ययादेः इत्यस्मात् सूत्रात् संख्या अपि च अव्यय इति विषयद्वयमपि अनुवर्तते खलु। अतः संख्यादित्वं प्रकृते वर्तते। अतः अहस्रवैक इत्यनेन अच् प्रत्ययः भवति इत्यर्थः। अतः रात्राः इति पुंस्त्वं प्रबाध्येतेन क्लीबत्वं भवति। अतः द्विरात्रम् इत्येव वक्तव्यम्। एवमेव त्रयाणां रात्रीणां समाहारः त्रिरात्रम् इत्येव वक्तव्यम्। एवञ्च नवरात्रिः, नवरात्रः, नवरात्राः, नवरात्रयः इत्यादयः प्रयोगाः अपि असाधव एव। नवानां रात्रिणां समाहारः नवरात्रम् इत्येव वक्तव्यम् भवतु। अग्रिमम् उदाहरणं ददाति गणरात्रम्। इदमपि संख्यापूर्वपदस्य रात्रम् इत्यस्य क्लीबत्वस्य एव उदाहरणं भवति। ननु अत्र गणशब्दः कथं संख्यावाचकः इति चेत् तत् कथयति। गणशब्दः बहुपर्याये उपयुज्यते। अतः बहु च काञ्चित् संख्यां बोधयति। अतः तदस्य गणशब्दस्यापि संख्यासंज्ञा भवति। केन? बहु गणवतुडति संख्या इत्यनेन। अतः संख्यात्वं वर्तते। तर्हि तत्र गणानां रात्रीणां समाहारः इति द्विगुः क्रियते। गणानां नाम बहूनां रात्रीणाम् अथवा बह्वीनां रात्रीणां समाहारः इति द्विगुः तत्र भवति। समासान्तः अच् प्रत्ययः केन? अहस्रवैक इत्यनेन एव तत्र संख्या इत्यस्य अनुवर्तनात्। अतः अजन्तस्य प्रकृते गणरात्र इति शब्दस्य पुंस्त्वं प्राप्तं रात्राः पुंस् इत्यनेन। परन्तु प्रकृत लिङ्गानुशासनस्य सूत्रेण तत्र नपुंसकत्वम् एव विधीयते। अतः गणरात्रम् इति रूपं सिद्ध्यति। एवं खलु? भवतु। एतावान् विशेषः रात्राः पुंसि इति सूत्रगतः वर्तते।
समीचीनम्। अधुना तावत् वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रम् एवं भवति। अपथन्नपुंसकम् इति। तत्र द्वितीयाध्यायस्य चतुर्थपादस्य 30 सूत्रं, नाम रात्राः पुंसि इति सूत्रानन्तरम् एव साक्षात् इदं सूत्रं वर्तते। अपथम् इति प्रथमान्तं पदं वर्तते। नपुंसकम् इत्यपि प्रथमान्तं पदं वर्तते। अपथम् इत्यस्य विग्रहः तत्र नपन्थाः इति विग्रहः भवितुम् अर्हति। उदाहरणे स्पष्टं भविष्यति। तदेव कथयति, व्याख्याता कथयति। प्रकृते तत्पुरुषः इत्येव। तत्पुरुषः इत्यस्य अनुवर्तनं भवति इत्यर्थः। अपथं नपुंसकम् इति तत्पुरुष समासे यत् अपथम् इति सिद्ध्यति खलु, तस्य नपुंसकलिङ्गत्वमेव, तत् नपुंसकलिङ्गे एव भवति इत्यर्थः। अपथ शब्दः तत्पुरुषस्थः यः वर्तते सः नपुंसकलिङ्गः भवति, सः शब्दः अथवा अपथम् इति पदं नपुंसकलिङ्गे भवति इत्यर्थः। लिङ्गविधायकमेव इदं सूत्रम्। तत्र कथयति नपन्थाः इति विग्रहे, व्याख्याता कथयति नपन्थाः इति विग्रहे नञ् समासे नयः नस्य लोपे एवं खलु, केन न लोपो नयः इत्यनेन लौकिकविग्रहः कः कृतः, नपन्थाः। अलौकिकविग्रहः कथं भविष्यति, न पथिन सु इति। ततः नकारस्य लोपः भवति, न लोपो नयः इत्यनेन अपथिन् इति आयाति। ततः ऋक्पूरब्धूः पथामानक्षे इत्यनेन सूत्रेण अप्रत्ययः भवति। इति प्रत्ययः इत्यर्थः। इत्यप्रत्यये कथयति खलु व्याख्याता, इत्यप्रत्यये नाम इति अप्रत्यये का स्थितिः जायते, अपथिन् इति। ततः टिलोपः भवति, नान्तत्वम् अस्ति अतः नस्तद्धिते इत्यनेन टिलोपः अत्र भवति। ततश्च इन् इति टी भागः गच्छति। का स्थितिः आयात, अपथ इति सिद्ध्यति। सः अपथ शब्दः नपुंसकलिङ्गः, नपुंसकलिङ्गे भवति इति एतेन उच्यते। तत्र कथ्यते नाम पर्वल्लिङ्गतायाः अयम् अपवादः। अग्रे कथयति पर्वल्लिङ्गतापवादः। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः, तत्पुरुषः खलु नञ् तत्पुरुषः खलु, नञ् इत्यनेन सः तत्पुरुषः भवति खलु। अतः परवल्लिङ्गं स्यात्। परशब्दः कः, न पथिन् इत्यनयोः इति चेत् पथिन्। सः कस्मिन् लिङ्गे भवति, सः शब्दः तत्र नपुंसक पुल्लिङ्गे भवति। पन्थाः, पन्थानौ, पन्थानः एवं रीत्या रूपाणि भवन्ति। तथा चेत् अपन्थाः इति स्यात्। अतः तत्प्रबाध्य प्रकृते नपुंसकत्वम् एतेन सूत्रेण उच्यते। अपथन् नपुंसकम् नाम नपुंसकलिङ्गस्य एव अपथम् इत्यस्य साक्षात् अत्र निपातनमेव क्रियते। अतः तन्निपातनवशात् अत्र अस्य नपुंसकता अवगन्तव्या। अतः अपथम् इति नाम न पन्थाः, नाम एषः पन्थाः नास्ति इति वक्तुम् अपथम् इदम् इति वक्तुं शक्नुमः। भवतु। अग्रे कथयति तत्पुरुषः इत्येव।
परवल्लिङ्गम् इत्यतः तदनुवृत्तेः इति भावः। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यस्मात् केवलस्य तत्पुरुषः इत्यस्य एव तत्पुरुषपदस्य एव तत्र अनुवर्तनं भवति इति। नाम अपथम् इति क्व नपुंसकतां भजते, यत्र तत्पुरुषसमासप्रसङ्गः अस्ति केवलं तत्रैव कथयति द्वन्द्वग्रहणं तु नानुवर्तते। द्वन्द्वग्रहणं नानुवर्तते, द्वन्द्वतत्पुरुषयोः इत्यतः द्वन्द्वग्रहणं नानुवर्तते। कुतः? अयोग्यत्वात्। नाम नयः परे पथिन् शब्दे सति द्वन्द्वसमासः न भवति सूतराम्। अतः तस्य प्रकृते अयोग्यता वर्तते। अतः द्वन्द्वः अयोग्यतावशादेव प्रकृते नानुवर्तते, तत्पुरुष इत्येव अनुवर्तते इत्यर्थः इति आशयं मनसि कृत्य उक्तवान् मूले तत्पुरुषः इत्येव। तत्पुरुषस्थः अपथशब्दः एव तत्र गृह्यते, तस्य तत्र नपुंसकलिङ्गत्वं भवति। अग्रे कथयति अन्यत्र तु, नाम तत्पुरुषेतरस्थले अन्यत्र तु अपथो देशः। तत्र अपथो देशः, अत्र बहुव्रीहिः वर्तते। न विद्यते पन्थाः यस्मिन् देशे। अविद्यमानः पन्थाः, न विद्यते पन्थाः यस्मिन् देशे। अथवा अविद्यमानः पन्थाः यस्य, एवं विग्रहः कर्तव्यः। तत्र बहुव्रीहि समासः वर्तते। अयोस्त्यर्थानां तत्सर्वम् अग्रे पठिष्यते। अतः बहुव्रीहि समासे सति तत्र नपुंसकत्वं न भवति। अतः तत्पुरुषे एव नपुंसकत्वं वक्तव्यम् अपथम्। तत्र तु देश इति शब्दस्य विशेष्यस्य यल्लिङ्गं तदेव लिङ्गम् अपथशब्दस्य अपि भविष्यति। अयं देशः अपथः देशः वर्तते, अत्र मार्गाः न सन्ति इत्यर्थः। अग्रे कथयति कृतसमासान्तनिर्देशान्नेह अपन्थाः। नाम अपथन्नपुंसकम् इत्यत्र समासान्त अपथ इति शब्दस्य निर्देशः कृतः वर्तते। अतः समासान्तप्रत्ययः यत्र अपथिन् इति शब्दात् भवति तत्रैव नपुंसकलिङ्गत्वं भवति। पर्वलिङ्गतायाः बाधं विधाय नपुंसकलिङ्गत्वम् एतेन सूत्रेण अपथशब्दस्य अवगन्तव्यम्। यत्र तु तत्पुरुषस्थात् अपथिन् इति शब्दात् यस्मिन् पक्षे समासान्तप्रत्ययः न भवति तत्र तु परवल्लिङ्गता एव, तत्र तु अपन्थाः इत्येव। तर्हि अत्र जिज्ञासा जायते, किं भोः अपथिन् इति शब्दात् किं समासान्तः प्रत्ययः उच्यते इत्येतत् सत्यं। अपथिन् इति शब्दात् समासान्तप्रत्ययस्य अ इति प्रत्ययस्य किं विकल्पः उच्यते, यश्च अ इति प्रत्ययः अस्माभिः रिक्पूरब्धूः पथामानक्षे इत्यनेन कृतः इत्येतत् सत्यं। सः विकल्पः अग्रिमप्रकरणेषु पठनीयः वर्तते। तत्र सूत्रं भवति पथो विभाषा इति। रिक्पूरब्धूः पथामानक्षे इत्यतः अपि पूर्वम् अष्टाध्याय्यां पथिन् शब्दविषये नियमः तत्र क्रियते। पथो विभाषाः नाम पथिन् शब्दात् समासान्तः, पथिन्नन्तात् समस्तपदात् समासान्तप्रत्ययः विभाषा विकल्पेन भवति। अतः अप्रत्ययः एकस्मिन् पक्षे भवति, अपरस्मिन् पक्षे सः समासान्त अप्रत्ययः नास्ति। सूत्रकारेण तु तत्र अपथिन् इति समासान्तत्वेन पठितः। अपथन् नपुंसकम् इत्यत्र अपथम् इति पदं समासान्तत्वेन पठितं वर्तते। यत्र समासान्तप्रत्ययः तावन्न भवति तत्र तु पर्वल्लिङ्गता प्रवर्तते एव, तत्र एतेन बाधः भवितुं नार्हति। अतः समासान्तप्रत्ययाभावपक्षे अपन्थाः इत्येव प्रयोगः भवति इत्यर्थः।
एवं खलु तदेव उक्तवान् पथो विभाषा इति समासान्तविकल्पः पथः संख्या व्ययादेः इति वक्ष्यमाणवार्तिकेन गतार्थमेव इदं सूत्रम्। अग्रे एकं वार्तिकं पठिष्यते पथः संख्या व्ययादेः इति। नाम पथिन् शब्दः यदि संख्यापूर्वः अव्ययपूर्वश्च यदि भवति तदा तादृशपथिन् शब्दस्य नपुंसकत्वं भवति इति अग्रे पठिष्यते। तेन इति वार्तिकेन गतार्थमेव इदं सूत्रं, नाम तेन वार्तिकेनापि इदमेव विधानं विधीयते। तद् अग्रे स्फुटी भविष्यति। भवतु। एतावान् विशेषः अपथन् नपुंसकम् इत्यत्र वर्तते। अधुना वयं तत्र अग्रिमं सूत्रं प्रविशन्तः स्मः। अग्रे सूत्रं वर्तते अर्धर्चाः पुंसि च इति। साक्षात् अग्रिममेव सूत्रं वर्तते अष्टाध्याय्याम् अपि। तत्र पदद्वयं भवति। अर्धर्चाः इति एकं पदं भवति, पुंसि इति द्वितीयं पदं भवति। अर्धर्चाः इति प्रथमाविभक्तेः बहुवचनान्तः प्रयोगः, पुंसि इति सप्तमीविभक्तेः एकवचनान्तः प्रयोगः भवति। नपुंसकम् इत्यस्य अनुवर्तनम् अत्र भवति। कुतः? अपथन् नपुंसकम् इत्यस्मात् च इत्यनेन गृह्यते तत्। कः सूत्रार्थः चेत् अर्धर्चादयः, अर्धर्चादिः कश्चन गण एव, तस्मिन् गणे केचन शब्दाः पठिताः वर्तन्ते। गणपाठ चर्चा अत्र उपस्थिता इति कृत्वा वयं सकृत् गणपाठं पश्यामः। यत्र यत्र यः यः गणपाठः आयाति तत्तद् गणपाठस्य वयं शब्दान् पठामः इति अस्माकं काचित् परिपाटिः। 30 सूत्रं किल। अहं सद्यः गणपाठम् उद्घाटयन्नस्मि। तत्र बहवः शब्दाः गणपाठे पठिताः वर्तन्ते, परन्तु प्रसङ्गवशात् अस्माभिः सकृद्वा जीवने पाणिनेः गणपाठस्य पाठः कर्तव्यः। यद्यपि गुरुकुलादिषु तु ब्रह्मचारिणः गणपाठमपि स्मरन्ति, तेषां तथा मेधा बुद्धेः च वैशिष्ट्यं यावच्छक्यम् अस्माभिरपि इमाः विद्याः बुद्धौ कण्ठे वा स्थापनीयाः। कतिपये एव वयं शास्त्रे प्रवृत्तिमन्तः, अतः निश्चयेन अस्माभिः ऋषीणां विद्यायाः संरक्षणं कर्तव्यम्। अस्तु, भवतु। यद्यपि विद्याः अस्मान् रक्षन्ति, अस्माकं विद्यारक्षणं नाम तस्य अवधारणम् इत्यर्थः। भवतु। कथं तत्र शब्दाः वर्तन्ते? अर्धर्च, गोमय, कषाय, कार्षापण, कुतप, कुसप, सरक, कंस, दिवस, यूष, अंधकार, दंड, कमंडलु, मंड, भूत, द्वीप, द्यूत, चक्र, धर्म, कर्मन्, मोदक, शतमान, यान, नख, नखर, चरण, पुच्छ, दाडिम, हिम, रजत, सक्तु, पिधान, सार, पात्र, घृत, सैंधव, औषध, आढक, चषक, द्रोण, खलीन, पात्रीव, षष्टिक, वारबाण, वारवारण, प्रोथ, कपित्थ, शुष्क, शाल, शील, शुक्ल, शुल्क, शुक्ल शब्दोऽपि अस्ति, शुल्क शब्दोऽपि अस्ति। शीधु, कवच, रेणु, ऋण, कपट, शीकर, मुसल, सुवर्ण, वर्णन, पूर्व, चमस, क्षीर,
कर्ष आकाश अष्टापद मंगल निधन निर्यास जृंभ वृत्त पुस्त बुस्त ष्वेडित शृंग निगड खल मूलक मधु मूल स्थूल शराव नाल वप्र विमान मुख प्रग्रीव शूल वज्र कटक कंटक कर्पट शिखर कल्क वल्कल नट नटमक नाटमस्तक वलय कुसुम तृण पंक कुंडल किरीट कुमुद अर्बुद अंकुश तिमिर आश्रय भूषण इक्कस इश्वास मुकुल वसंत तटाक तडाग पिटक विटंक विडंग पिण्याक माष कोश फलक दिन दैवत पिनाक समर स्थाणु अनीक उपवास शाक कर्पास विशाल चशाल चखाल खंड दर विटप रण बल मक मृणाल हस्त आर्द्र हल सूत्र तांडव गांडीव मंडप पटः सौध योध पार्श्व शरीर फल छल पुर पुरा राष्ट्र अंबर बिंब कुट्टिम मंडल कुक्कुट कुडप ककुद खंडल तोमर तोरण मंचक पंचक पुंख किं पुंख इति अस्तु मध्य बाल छाल वल्मीक वर्ष वस्त्र वसु देह उद्यान उद्योग स्नेह स्तेन स्तन स्वर संगम निष्क क्षेम शूक क्षत्र पवित्र यौवन कलह मालक पालक मूषिक मंडल वल्कल कुज कुंज विहार लोहित विषाण भवन अरण्य पुलिन दृढ़ आसन ऐरावत शूर्प तीर्थ लोमन लोमश तमाल लोह दंडक शपथ प्रतिसर दारु धनुष मान वर्चस्क कूर्च तंडक मठ सहस्र ओदन प्रवाल शकट अपराह्न नीड शकल तंडुल इत्यर्धर्चादिः एतावन्तः शब्दाः अर्धर्चादिगणे अन्तर्भवन्ति भवतु। तत्र कथयति कुतः अर्धर्चाः इति पदेन कुतः गणः एव गृह्यते, अर्धर्चादिः पुंसि इति कुतः नोक्तम् चेत् कथयति बहुवचनात् तदादीनां ग्रहणं नाम बहुवचनं प्रयुक्तम् अतः बहुवचनेन ज्ञायते नाम एषः कश्चन गणः वर्तते, तत्र बहवः शब्दाः वर्तन्ते, अतः तदादीनां नाम अर्धर्च इति शब्दः येषाम् आदौ वर्तते तेषां शब्दानाम् इत्यर्थः अर्धर्चादयः इति। अतः एतादृशः सूत्रार्थः आयातः। अर्धर्चादयः शब्दाः पुंसि क्लीबे च स्युः। तत्र अपधन्नपुंसकम् इत्यस्मात् नपुंसकम् इत्यस्य अनुवृत्तेः। अर्धर्चः इति शब्दस्य सिद्धिं करोति। किम् ऋचः अर्थम् इति विग्रहे अर्धन्नपुंसकम् इति समासः। रिक्पूरब्धूः पथामानक्षे इत्यनेन सूत्रेण अच् प्रत्ययः अर्ध ऋच यणसन्धिः गुणसन्धिः कृष्णर्धि इतिवत् अर्धर्च अर्धर्चा इति।
कथयति परवल्लिङ्गं स्त्रीत्वं बाधित्वा नपुंसकत्वविकल्पः। परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः ऋच शब्दः ऋग्वेदपर्यायः तत्र स्त्रीलिङ्गे भवति। एषा ऋक् इति वदामः। अतः परवल्लिङ्गत्वात् अत्र स्त्रीलिङ्गता प्राप्ता, परन्तु प्रकृते कुतः तत्पुरुषः अस्ति खलु इति। यदि परवल्लिङ्गता एव स्यात् तर्हि तु अर्धर्क् इति अनिष्टः प्रयोगः समासान्तः अपि अस्ति खलु। सत्यं सत्यं। तर्हि अर्धर्चा इति स्त्रीत्वे स्यात्, परन्तु तत्तु नापेक्षितम् इति कृत्वा अर्धर्चादिगणः तत्र निर्मितः। तस्मिन् शब्दाः पठिताः केचन, तेषाञ्च लिङ्गद्वयम् पुल्लिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति। तदेव कथयति परवल्लिङ्गं स्त्रीत्वं बाधित्वा पुंनपुंसकत्वविकल्पः। पुंनपुंसकत्वविकल्पः एतेन विधीयते इत्यर्थः। एवं खलु। अन्यदुदाहरणं दत्तवान् ध्वजः, ध्वजं, ध्वजशब्दः अपि तत्र गणे वर्तते इति कृत्वा तस्यापि प्रकृते विकल्पेन पुंस्त्वं भवति। एकस्मिन् पक्षे पुंलिङ्गता, अपरस्मिन् पक्षे नपुंसकलिङ्गता भवति। स्त्रीलिङ्गता तु न भवति खलु। स्त्रीलिङ्गता प्रकारान्तरेण स्यात् कदाचित् भवतु, परन्तु गणे पाठसामर्थ्यात् तु लिङ्गद्वयम् इत्येव सद्यः बुद्धौ स्थापनीयम्। एतावान् विशेषः अर्धर्चाः पुंसि च इति सूत्रगतः वर्तते। इदानीं वयम् अग्रिमसूत्रे प्रविशामः। अग्रिमं सूत्रं तत्र भवति जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् इति। तत्र पदच्छेदः तत्सूत्रस्य इदानीं कर्तव्यः। सूत्रे प्रथमं पदं भवति जात्याख्यायाम्, सप्तमी विभक्तेः एकवचनान्तम्। एकस्मिन् इति अपि सप्तमी विभक्तेः एकवचनान्तम्। जात्याख्यायाम् इति तु स्त्रीलिङ्गे, एकस्मिन् इति सामान्येन नपुंसकलिङ्गे वा पुल्लिङ्गे अपि भवितुमर्हति। बहुवचनम्, प्रथमा विभक्तेः एकवचनम् अस्ति इदम्। बहूनां वचनं बहुवचनम्। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययम् इति पदच्छेदः। सूत्रे एव सूत्रार्थः अत्र निहितः वर्तते। भवतु। इदानीम् अग्रे सूत्रचतुष्टयम् अस्माभिः प्रकृते पठ्यमानं वर्तते। बहुत्वविधायकम् इदमेकं, ततः परं पठिष्यते अस्मदो द्वयोश्च, ततः परं फल्गुनी प्रोष्ठपदानाञ्च नक्षत्रे इति, ततः परं तिष्य पुनर्वसोर्नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यम्। तेन तत्तु द्वित्वविधायकम् तिष्य पुनर्वसु इति। सूत्रत्रयमिदं बहुत्वविधायकम् तिष्य पुनर्वसु इति च द्वित्वविधायकं सूत्रं पठिष्यते। इदं सूत्रचतुष्टयमत्र मध्ये यदुपात्तं वर्तते तदर्थं तत्त्वबोधिनीकारः कथयति। पश्यन्तु किं कथयति। तत्र पश्यन्तु। अतः सनपुंसकम् अर्धर्चाः पुंसि च सनपुंसकम् इत्यनयोः मध्ये अस्माभिः सद्यः एव लिङ्गविधानं पठितम् अर्धर्चाः पुंसि च इति। 30 तत् सूत्रं भवति। अपि च अग्रे पठिष्यते सूत्रं सनपुंसकम्
कौमुद्यां 17 तद् सूत्रं भवति। तयोः मध्ये अग्रे कथयति तत्त्वबोधिनीकारः जात्याख्यायाम् इति चतुस्सूत्र्याः संगतिः चिन्त्या। जात्याख्यायाम् इति एकम्, अस्मदोदयोश्चेति अपरम्, फल्गुनी प्रोष्ठपदानाम् इति तृतीयम्, तिष्यपुनर्वसु इत्यादि चतुर्थम् इति चतुस्सूत्री या वर्तते तस्याः अत्र संगतिः तु चिन्तनीया। नाम या धारा प्रचलन्ती अस्ति तस्यां धारायाम् एतत् सूत्रचतुष्टयस्य संगतिः, नाम किमर्थम् अत्र एतत् सूत्रचतुष्टयम् उपस्थापितवान् इति। नाम सम्बन्धः एव नास्ति, एवं खलु। प्रकृते तु लिङ्गचर्चा प्रवर्तते, प्रकृते मध्ये आगत्य बहुवचनविधायकानि इमानि सूत्राणि कुतः अत्र स्थाप्यन्ते इत्येतत् अस्याः संगतिः अत्र चिन्तनीया एव। चिन्तनीया नाम इदानीं कस्मिंश्चित् प्रकरणे वा इमानि सूत्राणि निवेशनीयानि खलु, अवशिष्टानि सन्ति इति कृत्वा अस्तु प्रकृते निवेशयामः इति कृत्वा अत्र पठितवान् दीक्षितः। अथवा क्वचित् वचनादिकथनसमये वा इमानि सूत्राणि कथयितुं शक्यन्ते, परन्तु दीक्षितः स्वस्य ग्रन्थस्य निर्माणे सोऽपि स्वतन्त्रः इति कृत्वा एतत् सूत्रचतुष्टयं सः अत्र उपात्तवान्। भवतु किमपि वा भवतु, अस्माभिः तु पठनीयम् अस्ति। अष्टाध्यायीक्रमं पुरस्कृत्य सूत्रस्य अर्थं सूत्रस्य पठनं वयं करिष्यामः। इदानीं वयं प्रथमाध्याये स्मः, तस्य द्वितीये पादे स्मः। द्वितीयपादे अपि तत्र इदम् 58 सूत्रं भवति। पदच्छेदः दृष्ट एव, तत्र जातेः आख्या जात्याख्या भवति, तस्यां जात्याख्यायाम् इति तत्र विग्रहः कर्तव्यः। अस्तु, किं कथयति व्याख्याता तत् पश्यामः। अवतरणिकापूर्वकं प्रविशामः अस्मिन् सूत्रे। आकृत्यधिकरणन्यायेन, आकृत्यधिकरणं क्व अस्माभिः पठितम्? जातेः किञ्चन लक्षणम् अस्माभिः पठितं वर्तते पूर्वं। क्व? स्त्रीप्रत्ययप्रकरणे। तत्रापि किं सूत्रं? जातेरस्त्रीविषयादयो पदः। तत्र जातशब्दः अस्माभिः स्फुटीकृतः वर्तते। तत्र कथं पठितम्? आकृतिग्रहणा जातिः लिङ्गानाञ्चन सर्वभाक् सकृताख्यातनिर्ग्राह्या गोत्रञ्च चरणैः सह। सम्यगेव पठितः खलु मया कारिका? सत्यं सत्यम्। आकृतिग्रहणा जातिः लिङ्गानाञ्चन सर्वभाक् सकृताख्यातनिर्ग्राह्या गोत्रञ्च चरणैः सह। तद् विवक्षितम् अत्र केन? व्याख्यात्रा। अतः तत्र पठितं प्रसङ्गं कथयन्नस्ति। किम्? आकृत्यधिकरणन्यायेन। आकृति अधिकरणे अस्माभिः जातेः लक्षणं सम्यक् पठितं। सा जातिः अत्र अवगन्तव्या। तस्य च अर्थः अस्माभिः विस्तरेण स्त्रीप्रत्ययप्रकरणे कृतः। तत्रैव स च अर्थः द्रष्टव्यः। अतः तत्रत्यं विषयम् एकवारं संस्मृत्य अत्र जात्याख्यायाम् इति सूत्रस्य विचारणां कुर्वन्ति निश्चयेन अत्र अक्षरशः स्पष्टता भविष्यति। तच्च अस्माभिः तत्रैव विस्तरेण पठितं वर्तते। श्रोतारः यदि इदमेव प्रकरणं पठन्तः सन्ति तर्हि आदौ तत्र गत्वा आकृतिग्रहणा जाति जातेरस्त्री इति सूत्रं सम्यक् पठित्वा अत्र आयान्ति चेत् सौकर्यं भवतु। कथयति आकृत्यधिकरणन्यायेन घटादिशब्दानां जातिवाचकत्वात् जातेः एकत्वात्
एकवचनमेव स्यात् इत्यारम्भः। जातिः एका एव भवति खलु। तर्हि जातिं प्रयोक्तुम् एकवचनमेव उपयुज्येत एवं किल। तथा चेत् उदाहरणाय घटे घटत्वं वर्तते। सहस्रं वा घटाः स्युः, कोटिशः वा घटाः स्थापिताः स्युः, 5 वा 100 वा घटाः स्युः, तेषु कम्बुगिरीवादिमत्वं घटत्वं यद्वर्तते तु एकमेव, तत्तु न भिद्यते खलु। अथ जातिः एका इति कृत्वा तत्र तस्याः कथनाय तत्र एकत्वम् एकवचनम् एव स्यात्, नाम एकवचनम् एव प्रयुक्तं स्यात्, परन्तु अपेक्षितं बहुवचनमपि। अतः अनेन सूत्रेण आरम्भः बहुत्वस्य क्रियते। जात्याख्यायाम् एकस्मिन् बहुवचनमनन्तरस्याम् इत्यस्य सूत्रार्थः शॉर्ट एंड स्मार्ट सूत्रार्थः उक्तः वर्तते। तद्विषये अपि चिन्तनं वयं कुर्मः। परन्तु नाम सूत्रगतानि पदानि आदाय अपि सरलतया अपि अस्माभिः सूत्रस्य अर्थः द्रष्टव्यः। नाम जात्याख्यायां, नाम जातेः आख्या यदा भवति तदा तस्यां गम्यमानायाम् एकस्मिन् अर्थे बहुवचनं विकल्पेन भवति इति एव सूत्रस्य अर्थः। तत्र जातिः नाम कश्चन एकः अर्थः भवति। तेन नित्यतया एकवचने एव प्राप्ते। कुतः? एकत्वार्थत्वात्। बहुवचनं पक्षे एतेन सूत्रेण विधीयते इति सूत्रस्य अर्थः सरलतया अवगन्तव्यः भवतु। तर्हि एकत्वमेव प्राप्तम्। एकत्वे प्राप्ते सति बहुत्वमपि भवतु। एतदर्थम् एतत् सूत्रारम्भः इत्यर्थः। तत्र कथयति अग्रे, जातिशब्दे एकत्वे बहुवचनं वा स्यात् इति अक्षरार्थः। नाम इति सूत्रे विद्यमानानाम् अक्षराणाम् अयम् अर्थः इति स्फुटीकृत एव अस्माभिः। तथा सति ब्राह्मणाः भोज्याः इत्यादौ, मूले उदाहरणं दत्तं, ब्राह्मणाः पूज्याः, एषः ब्राह्मणाः भोज्याः इति स्वीकुर्वन्नस्ति। ब्राह्मणाः भोज्याः इत्यादौ विशेषणात् न स्यात् इत्याशङ्क्या एकस्मिन् अर्थे विद्यमानः शब्दः बहून् अर्थान् वक्ति। अतः एकार्थः बहुवद् भवति इति लभ्यते। नाम एतादृशः सूत्रार्थः लभ्यते। अतः इत्यभिप्रेत्याह, नाम एतादृश अभिप्रायं स्वीकृत्य आह कथयति। किं कथयति? एकोप्यर्थ इति सूत्रार्थः कृतः खलु। एकोप्यर्थः वा बहुवद् भवति। एकः अपि अर्थः विकल्पेन बहुत्वं भजते इत्यर्थः। एवं खलु। किमुक्तं? नाम ब्राह्मणाः भोज्याः इत्यादिषु प्रयोगेषु विशेषणमपि प्रयुक्तं खलु। किं? भोज्याः। कस्य विशेषणं? ब्राह्मणाः इति। ब्राह्मणशब्दः तत्र जातिवाचकत्वेन अनेन स्वीकृतः वर्तते। तर्हि एकस्मिन् अर्थे विद्यमानः यः शब्दः वर्तते ब्राह्मणशब्दः, सः बहून् अर्थान् वक्ति, नाम बहून् अर्थान् कथयति। तेव ब्राह्मणाः भोज्याः अपि सन्ति, तेव पूज्याः अपि सन्ति इत्यादीन् बहून् अर्थान् कथयति इत्यर्थः। अतः एकार्थः बहुवत् भवति। स च एकार्थः बहुवत् नाम बहुत्ववत् भवति। बहुवचनत्वं लभ्यते भवति इत्यर्थः। अतः एतादृशः अर्थलाभः भवति इति अभिप्रेत्य आह, नाम इति अभिप्रायं स्वीकृत्य सः प्रकटयति, सूत्रार्थं कथयति। नाम एकोप्यर्थः बहुवद् भवति इति गूढः सूत्रार्थः। सामान्यः सूत्रार्थः तु कृत एव। कः? जातिशब्दे एकत्वे बहुवचनं वा स्यात् इति। जात्या एकः कश्चन अर्थः प्रकट्यते। अतः सः एकः अपि अर्थः बहुवत् प्रयुज्यते, नाम बहुत्वं तत्र प्रयुज्यते इति अभिप्रायः वर्तते सूत्रार्थ करणस्य अथवा कृतस्य सूत्रार्थस्य। तस्यापि स्पष्टीकरणं सरलतां विधाय अग्रे कथयन्नस्ति।
बहुत्व प्रयुक्तं कार्यं लभते इत्यर्थः। अतः उदाहरणं दत्तं ब्राह्मणाः पूज्याः, ब्राह्मणः पूज्यः। ब्राह्मणे ब्राह्मणत्वं पुरस्कृत्य जातित्वं वक्तव्यम्। प्राचीनैस्तु तत्र सम्पन्नाः यवाः, सम्पन्नाः व्रीहयः इति बहुत्वम्, अपि च सम्पन्नः यवः, सम्पन्नः व्रीहिः इति एकत्वं च। यवः जातिवाचकः, यवशब्दः जातिवाचकश्च व्रीहिशब्दः स्वीकृतः वर्तते, तत् स्वीकृत्य तत्र उदाहृतं वर्तते इत्यर्थः। तत्र बहुवचने तत्र बहुवचनस्थः प्रत्ययः आयाति, अतः बहुत्वं श्रूयते। एकवचने तु एकवचनस्थः एव प्रत्ययः आयाति इति कृत्वा एकवचनत्वं श्रूयते इति एतावान् विशेषः जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रगतः वर्तते। अन्यानि अपि वचनविधायकानि त्रीणि सूत्राणि अस्माभिः अग्रिमपाठे पठिष्यन्ते। सद्यः एतावदेव वयम् अत्र अद्यतनपाठाय विरामं दद्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।